ओम नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् अयोध्याकाण्डं 12-शततमः सर्गः। पादुकाप्रदानं तमप्रतिमतेजोभ्यां भ्रातृभ्यां रोमहर्षणं विस्मिता सङ्गमं प्रेक्ष्य समवेतामहर्षयः। अन्तर्हितास्त्वर्षिगणाः सिद्धाश्च परमर्षयः। तौ भ्रातरौ महात्मानौ काकुस्थौ प्रशशंसिरे। सदन्यो यस्य पुत्रौ द्वौ धर्मज्ञौ धर्मविक्रमौ। श्रुत्वा वयं हि सम्पाशाम् उपाभ्यां स्पृहयामहे। तदस्पृशिगणा क्षिप्रं दशग्रीववदैषिणः भरतं राजशार्दूलम् इत्यूचुः सङ्गदावचः। कुले जातमहाप्राज्ञ महावृत्तमहायशः। ग्राह्यं रामस्य वाक्यं ते पितरं यद्यवेक्षसे। सदा नृणमिमं रामं वयमिच्छामहे पितुः। अनुनद्वाच कैकेय्याः स्वर्गं दशरथो गतः। एतावदुक्त्वा वचनं गन्धर्वा समहर्षयः। राजर्षयश्चैव तदा सर्वे स्वां स्वां गतिं गताः। क्लादितस्तेन वाक्येन शुभेन शुभदर्शनः। रामः संहृष्टवदनः तान् ऋषीनव्यपूजयन्। त्रस्तगात्रस्तु भरतः सवाचा सज्जमानया। कृताञ्जलिरिदं वाक्यं राघवं पुनरब्रवीत्। राजधर्ममनुप्रेक्ष्य कुलधर्मानुसन्ततिं कर्तुमर्हसि काकुस्थ मम मातुश्च याचनां। रक्षितुं सुमहद्राज्यम् अहमेकस्तु नोत्सहे। पौरजानपदां चापि रक्तान् रञ्जयितुं तथा। ज्ञातयच्च हि योधाच्च मित्राणि सुहृदच्छनः। त्वामेव प्रतिकाङ्क्षन्ते भर्जन्यमिव कर्षकाः। इदं राज्यं महाप्राज्ञ स्थापय प्रतिपत्य हि। शक्तिमानसि काकुस्थ लोकस्य परिपालने। इत्युक्त्वा न्यपतद्भ्रातुः पादयोर्भरतस्तथा। भृशं सम्प्रार्थयामास राममेव प्रियं वदः। तमङ्गे भ्रातरं कृत्वा रामो वचनमब्रवीत्। श्यामं नलिनपत्राक्षं मत्तहंसस्वरस्वयम्। आगदा त्वामियं बुद्धिः स्वजा वैनयिकी चया। भृशमुत्सहसे ताद रक्षितुं पृथिवीमपि। अमात्यैश्च सुहृद्भिश्च बुद्धिमद्भिश्च मन्त्रिभिः। सर्वकार्याणि सम्मन्त्र्य सुमहान्त्यपि कारय। लक्ष्मीचन्द्रादपेयात्वा हिमवान् वा हिमं त्यजेत्। अदीयान् सागरो वेलां न प्रतिज्ञामहं पितुः। कामाद्वा तातलोभाद्वा मात्रा तुभ्यमितं कृतं। न तन्मनसि कर्तव्यं वर्तितव्यं च मातृवत्। एवं ब्रुवाणं भरतः कौसल्यासुतमब्रवीत्। तेजसादित्यसङ्काशं प्रतिपच्चन्द्रदर्शनम्। अतिरोहर्ह्यपादाभ्यां पादुके हेमभूषिते। एते हि सर्वलोकस्य योगक्षेमं विधास्यतः। सोऽधिरुह्य नरव्याघ्रः पादुके व्यवमुच्य च। प्रायच्छत् सुमहातेजाः भरताय महात्मने। सपादुके सम्प्रणम्य रामं वचनमब्रवीत्। 14 हि वर्षाणि जडाचीरधरो ह्यहं। फलमूलाशनो वीर भवेयं रघुनन्दन। तवागमनमाकाङ्क्षन् वसन् वैनगरात् बहिः। तव पादुकयोर्न्यस्य राजतन्त्रं परन्तप। 14 हि सम्पूर्णे वर्षे निरगूत्तम। न द्रक्ष्यामि यदि त्वां तु प्रवेक्ष्यामि हुताशनम्। तथेति च प्रतिज्ञाय तं परिष्वज्य सादरं। शत्रुघ्नं च परिष्वज्य भरतं चेदमब्रवीत्। मातरं रक्ष कैकेयीं
मा रोषं कुरुतां प्रति मया च सीतया चैव शक्तोऽसि रघुसत्तम इत्युक्त्वाश्रुपरीदाक्षक भ्रातरं विससर्जक सपादुके तै परदप्रतापवान् स्वलङ्कृते सम्परिगृह्य धर्मविद् प्रदक्षिणं चैव चकार राघवं चकार शैवोत्तमनागमूर्धनीम् अतानुपूर्व्यात् प्रदिनन्त्य तं जनं कुरुं च मन्त्रि प्रकृतिस्तदानुजं व्यसर्जयद् राघववंशवर्धनः स्थिरस्वधर्मे किमवानिवाचलः तं मातरो बाष्पगृहीतकण्ठ्यः दुःखेन नामन्त्रयितुं किशेकुः सत्वेव मातृरभिवाद्य सर्वाः रुदन् कुटीं स्वां प्रविवेश रामः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे पादुकाप्रदानं नाम 12अधिकशततमः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।